ఇప్పుడు మనం విష్ణు సూక్తం యొక్క రెండవ భాగాన్ని నేర్చుకుందాం. నేర్చుకునే ముందు గణపతి ప్రార్థనతో ఈనాటి కార్యక్రమాన్ని ప్రారంభించుకుందాం. గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనః శృण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ఓం. నేను ఒకసారి చెప్తాను, మీరు 2 సార్లు లైన్స్ రిపీట్ చేయండి. ఉభేతే విద్మరజసి उभेते विद्मरजसि उभेते विद्मरजसि पृथिव्या विष्णो देवत्वं पृथिव्या विष्णो देवत्वं पृथिव्या विष्णो देवत्वं उभेते विद्मरजसि पृथिव्या विष्णो देवत्वम् उभेते विद्मरजसि पृथिव्या विष्णो देवत्वम् उभेते विद्मरजसि पृथिव्या विष्णो देवत्वम् परमस्य वित्से परमस्य वित्से परमस्य वित्से विचक्रमे पृथिवी मेषयेताम् विचक्रमे पृथिवी मेष एताम् विचक्रमे पृथिवी मेष एताम् क्षेत्राय विष्णुर्मनुषे दशस्यन् क्षेत्राय विष्णुर्मनुषे दशस्यन् क्षेत्राय विष्णुर्मनुषे दशस्यन् ध्रुवासो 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 अस्य कीरयोजनासः अस्य कीरयोजनासः अस्य कीरयोजनासः ध्रुवासो अस्य कीरयोजनासः ध्रुवासो अस्य कीरयोजनासः ध्रुवासो अस्य कीरयोजनासः उरुक्षितिगुम् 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 सुजनिमाचकार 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 उरुक्षितिगुम् सुजनिमाचकार उरुक्षितिगुम् सुजनिमाचकार उरुक्षितिगुम् सुजनिमाचकार त्रिर्देवः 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 पृथिवी मेष एताम् पृथिवी मेष एताम् पृथिवी मेष एताम् त्रिर्देवः पृथिवी मेष एताम् त्रिर्देवः पृथिवी मेष एताम् त्रिर्देवः पृथिवी मेष एताम् विचक्रमे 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 शतर्च सम्महित्वा शतर्च सम्महित्वा शतर्च सम्महित्वा विचक्रमे शतर्च सम्महित्वा विचक्रमे शतर्च सम्महित्वा विचक्रमे शतर्च सम्महित्वा प्रविष्णुरस्तु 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 तव सस्तवीयान् तव सस्तवीयान् तव सस्तवीयान् प्रविष्णुरस्तु तव सस्तवीयान् प्रविष्णुरस्तु तव सस्तवीयान् प्रविष्णुरस्तु तव सस्तवीयान् त्वेषगुह्यस्य त्वेषगुह्यस्य
त्वेषगुह्यस्य स्थविरस्य नाम स्थविरस्य नाम स्थविरस्य नाम द्वेषगुह्यस्य स्थविरस्य नाम त्वेषगुह्यस्य स्थविरस्य नाम त्वेषगुह्यस्य स्थविरस्य नाम ఈ పారాగ్రాఫ్ని మొదటి నుంచి ఒకసారి కలిపి చెప్పుకుందాం. ఉభేతే విద్మరజసి నుంచి. उभेते विद्मरजसि पृथिव्या विष्णो देवत्वं परमस्य वित्से विचक्रमे पृथिवीमेष एतां क्षेत्राय विष्णुर्मनुषे दशस्यन् ध्रुवासो अस्य कीरयोजनासः उरुक्षितिगुं सुजनिमाचकार त्रिर्देवः पृथिवीमेष एतां विचक्रमेष तच्च सम्महित्वा प्रविष्णुरस्तु तव सस्तवीयान् त्वेषगुह्यस्य स्थविरस्य नाम अतो देवा अवन्तु नो अतो देवा अवन्तु नो अतो देवा अवन्तु नो అది अतो देवा अवन्तु नो अतो देवा अवन्तु नो अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे यतो विष्णुर्विचक्रमे यतो विष्णुर्विचक्रमे अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या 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 सप्तधामभिः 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 पृथिव्या सप्तधामभिः पृथिव्या सप्तधामभिः पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे इदं विष्णुर्विचक्रमे इदं विष्णुर्विचक्रमे त्रेधानि दधे पदम् त्रेधानि दधे पदम् त्रेधानि दधे पदम् इदं विष्णुर्विचक्रमे त्रेधानि दधे पदम् इदं विष्णुर्विचक्रमे त्रेधानि दधे पदम् इदं विष्णुर्विचक्रमे त्रेधानि दधे पदम् समूढमस्य पागुं सुरे समूढमस्य पागुं सुरे समूढमस्य पागुं सुरे त्रीणि पदा विचक्रमे त्रीणि पदा विचक्रमे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः विष्णुर्गोपा अदाभ्यः विष्णुर्गोपा अदाभ्यः त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् ततो धर्माणि धारयन् ततो धर्माणि धारयन् विष्णोः कर्माणि विष्णोः कर्माणि विष्णोः कर्माणि पश्यत यतो पश्यत यतो पश्यत यतो विष्णोः कर्माणि पश्यत यतो विष्णोः कर्माणि पश्यत यतो विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे व्रतानि पस्पशे
व्रतानि पस्पशे विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा इन्द्रस्य युज्यः सखा इन्द्रस्य युज्यः सखा ఇక్కడ వరకు ఈ పారాగ్రాఫ్ని మనం కలిపి చెప్పుకుందాం. అతో దేవా అవంతునో అక్కడి నుంచి అతో देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पागुं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा तद्विष्णोः तद्विष्णोः परमं पदगुं परमं पदगुं तद्विष्णोः परमं पदगुं तद्विष्णोः परमं पदगुं तद्विष्णोः परमं पदगुं सदा पश्यन्ति सूरयः सदा पश्यन्ति सूरयः सदा पश्यन्ति सूरयः तद्विष्णोः परमं पदगुं सदा पश्यन्ति सूरयः तद्विष्णोः परमं पदगुं सदा पश्यन्ति सूरयः तद्विष्णोः परमं पदगुं सदा पश्यन्ति सूरयः दिवीव चक्षुराततं दिवीव चक्षुराततं दिवीव चक्षुराततं तद्विप्रासो विपन्यवो तद्विप्रासो विपन्यवो तद्विप्रासो विपन्यवो जागृवागुं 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 सस्सविन्धते सस्समिन्धते सस्समिन्धते जागृवागुं सस्समिन्धते जागृवागुं सस्समिन्धते जागृवागुं सस्समिन्धते तद्विप्रासो विपन्यवो जागृवागुं सस्समिन्धते तद्विप्रासो विपन्यवो जागृवागुं सस्समिन्धते तद्विप्रासो विपन्यवो जागृवागुं सस्समिन्धते विष्णोर्यत्परमं पदं विष्णोर्यत्परमं पदं विष्णोर्यत्परमं पदं तद्विप्रासो विपन्यवो जागृवागुं सस्समिन्धते विष्णोर्यत्परमं पदं तद्विप्रासो विपन्यवो जागृवागुं सस्समिन्धते विष्णोर्यत्परमं पदं तद्विप्रासो विपन्यवो जागृवागुं सस्समिन्धते विष्णोर्यत्परमं पदं पर्याप्त्या पर्याप्या पर्याप्या अनन्तरायाय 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 पर्याप्त्या अनन्तरायाय पर्याप्त्या अनन्तरायाय पर्याप्त्या अनन्तरायाय అది पर्याप्त्या पर्याप्त्या
पर्याप्त्या पर्याप्त्या अनन्तरायाय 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 सर्वस्तोमोति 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 पर्याप्त्या अनन्तरायाय सर्वस्तोमोति पर्याप्त्या अनन्तरायाय सर्वस्तोमोति पर्याप्त्या अनन्तरायाय सर्वस्तोमोति रात्र उत्तममहर्भवति रात्र उत्तममहर्भवति रात्र उत्तममहर्भवति सर्वस्याप्त्यै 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 सर्वस्य जित्यै सर्वस्य जित्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वमेव तेनाप्नोति सर्वमेव तेनाप्नोति सर्वं जयति सर्वं जयति सर्वं जयति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति ఈ లైన్ అంతా ఒకసారి నేను చెప్తాను, మీరు 2 టైమ్స్ దాన్ని రిపీట్ చేయండి. पर्याप्त्या अनन्तरायाय सर्वस्तोमोति रात्र उत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति पर्याप्त्या अनन्तरायाय सर्वस्तोमोति रात्र उत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति पर्याप्त्या अनन्तरायाय सर्वस्तोमोति रात्र उत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति తద్విష్ణోః పరమం పదం. అక్కడి నుంచి ఒకసారి కలిపి చెప్పుకుందాం ఈ పారాగ్రాఫ్. तद्विष्णोः परमं पदगुं सदा पश्यन्ति सूरयः दिवीव चक्षुराततम् तद्विप्रासो विपन्यवो जागृवागुं सस्समिन्धते विष्णोर्यत्परमं पदम् पर्याप्त्या अनन्तरायाय सर्वस्तोमोति रात्र उत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति. మనం నేర్చుకున్నటువంటి విష్ణు సూక్తం అంతా ఒకసారి పఠించుకుందాం. ఓం विष्णोर्नुकं वीर्याणि प्रवोचं यः पार्थिवानि विममेरजागुंसि यो अस्कभायदुत्तरगुं सधस्तं विचक्रमाणस्त्रेदोरुगायः विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोष्णप्त्रेस्थो विष्णोस्यूरसि विष्णोः ध्रुवमसि वैष्णवमसि विष्णवे त्वा तदस्य प्रियमभिपाथो अस्यां नरो यत्र देवयवो मदन्ति उरुक्रमस्य स हि बन्धुरित्था विष्णोः पदे परमे मध्व उत्सः प्रतद्विष्णुस्तवते वीर्याय मृगो न भीमः कुचरो गिरिष्ठाः
यस्योरुषु त्रिषु विक्रमणेषु अधिक्षियन्ति भुवनानि विश्वा परो मात्रया तनुवावृधाना न ते महित्वमन्वश्नुवन्ति उभे ते विद्मरजसि पृथिव्या विष्णो देवत्वं परमस्य वित्से विचक्रमे पृथिवीमेष एतां क्षेत्राय विष्णुर्मनुषे दशस्यन् ध्रुवासो अस्य कीरयोजनासः उरुक्षितिगुं सुजनिमाचकार त्रिर्देवः पृथिवीमेष एतां विचक्रमेष तच्च सम्महित्वा प्रविष्णुरस्तु तव सस्तवीयान् त्वेष गुह्यस्य स्थविरस्य नाम अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधानि दधे पदम् समूढमस्य पागुं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदगुं सदा पश्यन्ति सूरयः दिवीव चक्षुराततं तद्विप्रासो विपन्यवो जागृवागुं सस्समिन्धते विष्णोर्यत्परमं पदं पर्याप्त्या अनन्तरायाय सर्वस्तोमोतिरात्र उत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति ॐ शान्ति शान्ति शान्तिः. ఈనాటి ఈ విష్ణు సూక్తం రెండవ భాగాన్ని ముగించుకుంటూ కార్యక్రమాన్ని క్షమా ప్రార్థనతో కంక్లూడ్ చేసుకుందాం. వచ్చే భాగంలో మరొక చక్కని మంత్రంతో తిరిగి వేదం ట్యూటర్లో కలుసుకుందాం. ఓం యదక్షరపదభ్రష్టం మాత్రాహీనం తు యద్భవేత్ తత్సర్వం క్షమ్యతాం దేవా నారాయణ నమోస్తుతే. విసర్గబిందుమాత్రాణి పదపాదాక్షరాణి చ న్యూనాని చాతిరిక్తాని క్షమస్వ సాయీశ్వర. अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व साईश्वर. अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वर. हरिः ओं तत्सत् श्री साईश्वरार्पणमस्तु. ओम शांति शांति शांति.